इष्टिदेवी सुरसुन्दरी स्तुते। श्रीव्यासपूजितपदाम्बुजकोमलाङ्गी कार्तस्वराञ्चितविशेषविभूषिताङ्गी प्रालेयमौक्तिकशशाङ्कसुशोभिताङ्गी श्रीवाणी वासरपुरे तव सुप्रभातम्। श्रीगौतमीतटसमीकृतसैकतेन व्यासेन सेचन समाहितश्रीकरैश्च श्रीषोडशी मनुजपेन निरूपिता त्वं श्रीवाणी वासरपुरे तव सुप्रभातम्। वल्लीत्रयान्तरसुचक्रसमर्चनेन श्रीमन्त्रवाग्भवसमुच्छयकूटदेशे व्यक्यासिरोतुमितः।